श्री दुर्गा सप्तशती द्वितीयोऽध्यायः विनियोगः। ओम मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिकछन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ध्यानम्। ओम अक्षस्त्रकपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे मर्दिनीं यः महालक्ष्मीं सरोजस्थिताम्। ओम ह्रीं ऋषिर्वाच देवासुरमबुद्युद्धं पूर्णब्धशतं पुरा महिषासुराणामधीते देवानां च पुरन्दरे तत्रासुरैर्मावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशा कथयामासुर्देवाभिभविस्तरम् सूर्येन्द्राग्निनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वम् अमरारिविचेष्टितं शरणं वा प्रपन्नाः स्मो वदस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटिकुटिलाननौ तुटोतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसा कूटं ज्वलन्तम् इव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तो दिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्तं तद्बुन्नारि व्याप्तलोकत्रयं त्विषा यद्भूतच्छाम्भवं तेजस्तेना जायत तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेज श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा तथा समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्य मुदं प्रातुरमरा महिषार्दिताः शूलं शूलाद्बहिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवान् शापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलेशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावतात् गजात्
कालदण्डाद्यमयो दण्डं पाशं चाम्बूपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलम् समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालस्य दत्तान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरां सर्वबाहुषु विपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्यूरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान्वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै दत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता नदादोच्चैः साट्टहासं मुहुर्मुहुर्तस्यानादेन घोरेण कृत्सन्मातुरीतं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुभुः सकलालोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामुचुः सिंहवाहिनीम् तुष्टुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुतस्थूरुदायुधः आकिमेतदिति क्रोधादाभाष्य महिषासुरः अब्बदावत तं शब्दमशेषैरसुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रान्त्या नतव्यं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्जानिह्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्तसंस्थितां ततः प्रवृत्ते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपीतदिगन्तरं महिषासुरसेनानिश्चिक्षुराक्षो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशतभिश्च नियुतैरसिलोमा महासुरः अयुतानां शतैर्षड्भिर्बाष्कलो युयुधे रणे गजवाजिसहस्रौघैरनेकैः परिवारितः वृत्तो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्यो युतानां च पञ्चाशदभिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृतः युयुधोः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्विन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलैव प्रचिचच्छेद निजशस्त्रास्त्रवर्षिणि
अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरि सोऽपि क्रुद्धो दुतसुतो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्वीव हुताशनः निःश्वासान्मोचेयांश्च युध्यमानारणेऽम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवि शक्त्युपबृंहिताः अवादयन्तपट्टहान् गणाः शङ्खांस्तथा परे मृदुङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुविपाशेन बध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोतिता निपातेन गदया भूविशेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः शरौगेण कृताः केचिद्रणाजिरे शीनानुकारिणः प्राणान् मुमुचु स्त्रीदशार्दनः केषाञ्चिद्बाहवश्चिन्ना छिन्नग्रीवास्तथा परे क्षीरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्त्वपरे पेतुरो यां महासुराः एकबाह्यक्षिचरणाः केचिदेव्यादिविधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा युयुधुर्देव्या गृहीत परमायुधाः न नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धश्चिन्न शिरसः खड्गशक्तिवृष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवि मन्ये महासुराः पातितैरतनागैश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्रापूतस्महारणः शोणितौघा महानद्याः सद्यस्तत्र प्रसूत्रुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारु महाचयं स च सिंहो महानादमुत्सृज्यन् दुतकेसरः शरीरेभ्यो मरारीणामसुनीव विचिन्वति देव्या गणैश्चतैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः।